ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता तृतीयोऽध्यायः। तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इष्टान् भोगान् हि वो देवा। इष्टान् भोगान् हि वो देवा। दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो। तैर्दत्तानप्रदायैभ्यो। यो भुङ्क्तेस्तेन एव सः। यो भुङ्क्ते तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो। यज्ञशिष्टाशिनः सन्तो। मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापा। ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि। अन्नाद् भवन्ति भूतानि। पर्जन्यादन्नसम्भवः। पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो। यज्ञाद् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि। ब्रह्माक्षरसमुद्भवम्। ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म। नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम्। नानुवर्तयतीह यः। नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो। अघायुरिन्द्रिया रामो। मोघं पार्थ स जीवति। मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः। अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।